अथातः शुक्रशोणितशुद्धिशारीरं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिः वातपित्तश्लेष्मकुणपग्रन्थिपूतिपूय क्षीणमूत्रपुरीशरेतसः प्रचोत्पादनेन समर्था भवन्ति। तेषु वातवर्णवेदनं वातेन, पित्तवर्णवेदनं पित्तेन, श्लेष्मवर्णवेदनं श्लेष्मणा, कुणपगन्ध्यनल्पं च रक्तेन, ग्रन्थिभूतं श्लेष्मवाताभ्याम्, पूतिपूयनिभं पित्तश्लेष्माभ्याम्, क्षीणं प्रावुक्तं पित्तमारुताभ्याम्, मूत्रपुरीशगन्धिसन्निपातेनेति। तेषु कुणपग्रन्थिपूतिपूय क्षीणरेतसः कृच्छ्रसाध्याः, मूत्रपुरीशरेतसस्त्वसाध्या इति। आर्तवमपि त्रिभिर्दोषैः शोणितचतुर्थैः पृथग्द्वन्द्वैः समस्तैश्चोपसृष्टमबीजं भवति। तदपि दोषवर्णवेदनादिभिर्विज्ञेयम्। तेषु कुणपग्रन्थिपूतिपूय क्षीणमूत्रपुरीशप्रकाशमसाध्यम्, साध्यमन्यच्चेति भवन्ति चात्र। तेष्वाद्यान् शुक्रदोषां स्त्रीन् स्नेहस्वेदादिभिर्जयेत्। क्रियाविशेषैर्मतिमांस्तथा चोत्तरबस्तिभिः पाययेत नरं सर्पिर्भिषः कुणपरेतसि। धातकी पुष्पखदिरदाडिमार्जुनसाधितम् पाययेदथवा सर्पिः शालसारादिसाधितम्। ग्रन्थिभूते षटीसिद्धं पालाशेवापि भस्मनि परूषकवटादिभ्यां पूयप्रख्ये च साधितम्। प्रागुक्तं वक्ष्यते यच्च तत्कार्यं क्षीणरेतसि। विप्रभे पाययेत् सिद्धं चित्रकोशीरहिङ्गुभिः स्निग्धं वान्तं विरिक्तं च निरूढमनुवासितम्। योजयेत् शुक्रदोषार्तं सम्यगुत्तरबस्तिना। स्फटिकाभं द्रवं स्निग्धं मधुरं मधुगन्धि च शुक्रमिच्छन्ति केचित्तु तैलक्षौद्रनिभं तथा। विधिमुत्तरबस्त्यन्तं कुर्यादार्तवशुद्धये स्त्रीणां स्नेहादियुक्तानां च तस्सृष्वार्तवार्तिषु। कुर्यात् कल्कान् पिचूंश्चापि पथ्यान्याचमनानि च। ग्रन्थिभूते पिबेत्पाठां त्यूषणं वृक्षकाणि च। दुर्गन्धिपूयसङ्काशे मज्जतुल्ये तथार्तवे पिबेद्भद्रश्रियः क्वाथं चन्दनक्वाथमेव च। शुक्रदोषहराणां च यथा स्वमवचारणम् योगानां शुद्धिकरणं शेषास्वप्यार्तवार्तिषु। अन्नं शालियवं मद्यं हितं मांसं च पित्तलम्। शशासृक्प्रतिमं यत्तु यद्वालाक्षारसोपमम् तदार्तवं प्रशंसन्ति यद्वासो न विरञ्जयेत्। तदेवातिप्रसङ्गेन प्रवृत्तमनृतावपि असृग्दरं विजानीयादतोऽन्यद्रक्तलक्षणात्। असृग्दरो भवेत् सर्वः साङ्गमर्दः सवेदनः। तस्यातिवृत्तौ दौर्बल्यं भ्रमो मूर्च्छा तमस्तृषा। दाहः प्रलापः पाण्डुत्वं तन्द्रा रोगाश्च वातजाः। तरुण्याहितसेविन्यास्तमल्पोपद्रवं भिषक् रक्तपित्तविधानेन यथावत् समुपाचरेत्। दोषैरावृतमार्गत्वादार्तवं नश्यति स्त्रियाः। तत्र मत्स्यकुलत्थाम्लतिलमाशसुराहिताः। पाने मूत्रमुदश्विच्च दधिषुक्तं च भोजने क्षीणं प्रागीरितं रक्तं सलक्षणचिकित्सितम्। तथाप्यत्र विधातव्यं विधानं नष्टरक्तवत्। एवमदुष्टशुक्रः शुद्धार्तवाच ऋतौ प्रथमदिवसात् प्रभृति। ब्रह्मचारिणी दिवा स्वप्नाञ्जनाश्रुपात स्नानानुलेपनाभ्यङ्गनखच्छेदनप्रधावन हसनकथनातिशब्दश्रवणावलेखनानिलायासान् परिहरेत्। किं कारणम्?
दिवा स्वपन्त्या स्वापशीलः अञ्जनादन्धः रोदनाद्विकृतदृष्टिः स्नानानुलेपनाद्दुःखशीलः तैलाभ्यङ्गात्पुष्टि नखापकर्तनात् कुनखी प्रधावनाच्चञ्चलः हसनाच्छावदन्तौष्ठतालुजिह्वः प्रलापी चाधिकथनात् अतिशब्दश्रवणात् बधिरः अवलेखनात् खलतिः मारुतायाससेवनादुन्मत्तो गर्भो भवतीत्येवमेतान् परिहरेत् दर्भसंस्तरशायिनीं करतलशलावपर्णान्यतमभोजिनीं भविष्यम् त्रहं च भर्तुः संरक्षेत् ततः शुद्धस्नातां चतुर्थे हन्यहतवासः समलङ्कृतां कृतमङ्गलस्वस्तिवाचनां भर्तारं दर्शयेत् तत्तस्य हेतोः पूर्वं पश्येदृतस्नाता यादृशं नरमङ्गला तादृशं जनयेत् पुत्रं भर्तारं दर्शयेदतः ततो विधानं पुत्रीयमुपाध्यायः समाचरेत् कर्मान्ते चक्रमं ह्येतमारभेत विचक्षणः ततोपराह्ने पुमान्मासं ब्रह्मचारी सर्पिस्निग्धः सर्पिः क्षीराभ्यां शाल्योदनं भुक्त्वा मासं ब्रह्मचारिणीं तैलस्निग्धां तैलमाशोत्तराहारां नारीमुपेयाद्रात्रौ सामभिरभिविश्वास्य विकल्प्यैवं चतुर्थ्यां षष्ट्यामष्टम्यां दशम्यां द्वादश्यां चोपेयादिति पुत्रकामः येषूतरोत्तरं विद्यादायुरारोग्यमेव च प्रजा सौभाग्यमैश्वर्यं बलं च दिवसेषु वै अतः परं पञ्चम्यां सप्तम्यां नवम्यामेकादश्यां च स्त्रीकामः त्रयोदशी प्रभृतयो निन्द्याः तत्र प्रथमे दिवसे ऋतुमत्यां मैथुनगमनमनायुष्यं पुंसां भवति यश्च तत्राधीयते गर्भः स प्रसवमानो विमुच्यते द्वितीयेऽप्येवं सूतिकागृहे वा तृतीयेऽप्येवमसम्पूर्णाङ्गोऽल्पायुर्वा भवति चतुर्थे तु सम्पूर्णाङ्गो दीर्घायुश्च भवति न च प्रवर्तमाने रक्ते बीजं प्रविष्टं गुणकरं भवति यथा नद्यां प्रतिस्रोतः प्लाविद्रव्यं प्रक्षिप्तं प्रतिनिवर्तते नोर्ध्वं गच्छति तद्वदेतद्द्रष्टव्यम् तस्मान्नियमवतीं त्रिरात्रं परिहरेत् अतः परं मासादुपेयात् लब्धगर्भायाश्चैतेष्वहस्सु लक्ष्मणावटशृङ्गसहदेवा विश्वदेवानामन्यतमां क्षीरेणाभिषिच्य त्रींश्चतुरो वा बिन्दून् दद्याद्दक्षिणेनाशापुटे पुत्रकामायै न च तान्निष्ठीवेत् ध्रुवं चतुर्णां सान्निध्याद्गर्भस्याद्विधिपूर्वकम् ऋतुक्षेत्राम्बुबीजानां सामग्र्यादङ्कुरो यथा एवं जाता रूपवन्तः सत्त्ववन्तश्चिरायुषः भवन्तृणस्य मोक्तारः सत्पुत्राः पुत्रिणे हिताः तत्र तेजो धातुर्वर्णानां प्रभवः स यदा गर्भोत्पत्तावग्धातुप्रायो भवति तदा गर्भं गौरं करोति पृथिवी धातुप्रायः कृष्णम् पृथिव्याकाशधातुप्रायः कृष्णश्यामम् तोयाकाशधातुप्रायो गौरश्यामम् यादृग्वर्णमाहारमुपसेवते गर्भिणी तादृग्वर्णप्रसवा भवति इत्येके भाषन्ते तत्र दृष्टिभागमप्रतिपन्नं तेजो जात्यन्धं करोति तदेव रक्तानुगतं रक्ताक्षं पित्तानुगतं पिङ्गाक्षं श्लेष्मानुगतं शुक्लाक्षं वातानुगतं विकृताक्षमिति भवन्ति चात्र घृतपिण्डो यथैवाग्निमाश्रितः प्रविलीयते विसर्पत्यार्तवं नार्यास्तथा पुंसां समागमे बीजेऽन्तर्वायुना भिन्ने
द्वौ जीवौ कुक्षिमागतौ यमावित्यभिधीयेते धर्मेतरपुरःसरौ पित्रोरत्यल्पबीजत्वादासेक्यः पुरुषो भवेत् स शुक्रं प्राश्य लभते ध्वजोच्छ्रायमसंशयम् यः पूतियोनौ जायेत स सौगन्धिकसंज्ञितः स योनिषेफसोर्गन्धमाघ्राय लभते बलम् स्वे गुरे ब्रह्मचर्याद्य स्त्रीषु पुंवत् प्रवर्तते कुम्भीकः स तु विज्ञेय ईश्यकं शृणु चापरम् दृष्ट्वा व्यवायमन्येषां व्यवायेयः प्रवर्तते ईशकः स तु विज्ञेयः षण्डकं शृणु पञ्चमम् यो भार्यायामृतौ मोहादङ्गनेव प्रवर्तते ततः स्त्रीचेष्टिताकारो जायते षण्ढसंज्ञितः ऋतौ पुरुषवद्वापि प्रवर्तेताङ्गना यदि तत्र कन्या यदि भवेत् सा भवेन्नरचेष्टिता आसेक्यश्च सुगन्धी च कुम्भीकश्चेशकस्तथा सरेतसस्त्वमीज्ञेया अशुक्रः षण्ढसंज्ञितः अनया विप्रकृत्या तु तेषां शुक्रवः शिराः हर्षात् स्फुटत्वमायान्ति ध्वजोच्छ्रायस्ततो भवेत् आहाराचारचेष्टाभिर्यादृशीभिः समन्वितौ स्त्रीपुंसौ समुपेयातां तयोः पुत्रोऽपि तादृशः यदा नार्यावुपेयातां वृषस्यन्त्यौ कथञ्चन मुञ्चतः शुक्रमन्योन्यमनस्थिस्तत्र जायते ऋतुस्नाता तु या नारी स्वप्ने मैथुनमावहेत् आर्तवं वायुरादाय कुक्षौ गर्भं करोति मासि मासि विवर्ध्येत गर्भिण्या गर्भलक्षणम् कललं जायते तस्या वर्जितं पैतृकैर्गुणैः सर्पवृश्चिककूष्माण्डविकृताकृतयश्च ये गर्भास्त्वेते स्त्रियाश्चैव ज्ञेयाः पापकृतो भृशम् गर्भो वातप्रकोपेण दौर्हृदेवावमानिते भवेत् कुब्जः कुणिः पङ्गुर्मूको मिन्मिण एव वा माता पित्रोस्तु नास्तिक्यादशुभैश्च पुराकृतैः वातादीनां प्रकोपेण गर्भो वैकृतमाप्नुयात् मलाल्पत्वादयोगाच्च वायोः पक्वाशयस्य च वातमूत्रपुरीषाणि न गर्भस्थः करोति जरायुना मुखे छन्ने कण्ठे च कफवेष्टिते वायोर्मार्गनिरोधाच्च न गर्भस्थः प्ररोदिति निःश्वासोच्छ्वाससंक्षोभस्वप्नान् गर्भोऽधिगच्छति मातुर्निःश्वसितोच्छ्वाससंक्षोभस्वप्नसम्भवान् सन्निवेशशरीराणां दन्तानां पतनोद्भवौ तलेष्वसम्भवो यश्च रोम्णामेतत्स्वभावतः भाविताः पूर्वदेहेषु सततं शास्त्रबुद्धयः भवन्ति सत्त्वभूयिष्ठाः पूर्वजातिस्मरा नराः कर्मणा चोदितो येन तदाप्नोति पुनर्भवे अभ्यस्ताः पूर्वदेहे ये तानेव भजते गुणान् इति सुश्रुतसंहितायां शारीरस्थाने शुक्रशोणितशुद्धिशारीरं नाम 2. अध्यायः।